श्री राघवाष्टकम्। हरिः ओम्। राघवं करुणाकरं मुनिसेवितं सुरवन्दितं जानकी वदनारविन्ददिवाकरं गुणभाजनं वालिसूनो हितैषिणं हनुमत्प्रियं कमलेक्षणं यातु दानभयङ्करं प्रणमामि राघवकुञ्जरं मैथिलीकुचभूषणामलनीलमौक्तिकमीश्वरं रावणानुजपालनं रघुपुङ्गवं मम दैवतम् नागरीवनिताननाम्बुज बोधनीय कलेवरं सूर्यवंशविवर्धनं प्रणमामि राघवकुञ्जरं हेमकुण्डलमण्डितामलकण्ठदेशमरिन्दमं शातकुम्भमयूरनेत्रविभूषणेन विभूषितं चारुनूपुरहारकौस्तुभकर्णभूषणभूषितं भानुवंशविवर्धनं प्रणमामि राघवकुञ्जरं दण्डकाक्यवनेरतामरसिद्धयोगिगणाश्रयं शिष्टपालनतत्परं धृतिशालिपार्थकृतस्तुतिं कुम्भकर्णभुजाभुजङ्गविकर्तने सुविशारदं लक्ष्मणानुजवत्सलं प्रणमामि राघवकुञ्जरं केतकीकरवीरजातिसुगन्धिमाल्यसुशोभितं श्रीधरं निधिलात्मजाकुचकुङ्कुमारुणवक्षसं देवदेवमशेषभूतमनोहरं जगतां पतिं दासभूतभयापहं प्रणमामि राघवकुञ्जरं यागदानसमाधिहोमजपादिकर्मकर्तेर्द्विजैः वेदपारगतेरहन्निशमादरेण सुपूजितं ताटकावदहेतुमङ्गदतातवालिनिषूदनं पैतृकोदितपालकं प्रणमामि राघवकुञ्जरं लीलया करदूषणादिनिशाचरासु विनाशनं रावणान्तकमच्युतं हरियूधकोटिगणाश्रयं नीरजाननमम्बुजाग्रियुगं हरिभुवनाश्रयं देवकार्यविचक्षणं प्रणमामि राघवकुञ्जरं कौशिकेन सुशिक्षितास्त्रकलापमायतलोचनं चारुहासमनादबन्धुमशेषलोकनिवासिनं वासवादिसुरारिरावणशासनं च परां गतिं नीलमेघनिभाकृतिं प्रणमामि राघवकुञ्जरं राघवाष्टकमिष्टसिद्धिदमच्युताश्रयसाधकं मुक्तिमुक्तिफलप्रदं धनधान्यसिद्धिविवर्धनं रामचन्द्रकृपाकटाक्षदमादरेण सदा जपेत् रामचन्द्रपदाम्बुजद्वय सन्ततार्पितमानसः राम रामा नमोऽस्तुते जय रामभद्रा नमोऽस्तुते रामचन्द्रा नमोऽस्तुते जय राघवाय नमोऽस्तुते देवदेवा नमोऽस्तुते जय देवराजा नमोऽस्तुते वासुदेवा नमोऽस्तुते जय वीरराजा नमोऽस्तुते इति శ్రీరాఘవాష్టకం। ధన్యవాదములు। మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి।